नमो ह्रस्वाय च नमः। ॐ वामनाय च नमः। ॐ नमो बृहते च नमः। ॐ वर्षीयसे च नमः। ॐ नमो वृद्धाय च नमः। ॐ समृद्धने च नमः। ॐ नमो अग्र्याय च नमः। ॐ प्रथमाय च नमः। ॐ नमः आशवे च नमः। ॐ अहिराय च नमः। ॐ नमः शीघ्रियाय च नमः। ॐ शीभ्याय च नमः। ॐ नमः ऊर्म्याय च नमः। ॐ अवस्वन्याय च नमः। ॐ नमः स्रोतस्याय च नमः। ॐ द्वीप्याय च नमः। ॐ नमो ज्येष्ठाय च नमः। ॐ कनिष्ठाय च नमः। ॐ नमः पूर्वजाय च नमः। ॐ अमरजाय च नमः। ॐ नमो मध्यमाय च नमः। ॐ अपगर्भाय च नमः। ॐ नमो जघन्याय च नमः। ॐ बुद्धियाय च नमः। ॐ नमः सौभ्याय च नमः। ॐ प्रतिसत्याय च नमः। ॐ नमो याम्याय च नमः। ॐ क्षेम्याय च नमः। ॐ नमः उर्वर्याय च नमः। ॐ फल्याय च नमः। ॐ नमः श्लोक्याय च नमः। ॐ अवसान्याय च नमः। ॐ नमो वन्याय च नमः। ॐ कक्ष्याय च नमः। ॐ नमः श्रवाय च नमः। ॐ प्रतिश्रवाय च नमः। ॐ नमः आशुरेणाय च नमः। ॐ आशुरथाय च नमः। ॐ नमः शूराय च नमः। ॐ अवभिन्दते च नमः। ॐ नमो वर्मिणे च नमः। ॐ वरोधिने च नमः। ॐ नमो बिल्मिने च नमः। ॐ कवचिने च नमः। ॐ नमः श्रुताय च नमः। ॐ श्रुतसेनाय च नमः। ॐ नमो दुन्दुभ्याय च नमः। ॐ आहनन्याय च नमः। ॐ नमो धृष्णवे च नमः। ॐ प्रमृशाय च नमः। ॐ नमो दूताय च नमः। ॐ प्रहिताय च नमः। ॐ नमो निषङ्गिणे च नमः। ॐ विषुधिमते च नमः। ॐ नमस्तीक्ष।